प्रार्थनया वयम् आरम्भं कुर्मः। या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करः प्रभृतिभिर्देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा। शुक्लां ब्रह्मविचारसार परमाम् आद्या जगद्व्यापिनीं वीणापुस्तकधारिणीम् अभयदाम् जाड्यान्धकारापहाम्। हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदाम्। सर्वेषाम् आगतानां स्वागतम्। सम्प्रति महाकवेः कालिदासस्य रघुवंशमहाकाव्यस्य प्रथमसर्गस्य अध्ययनम् अस्माभिः क्रियमाणमस्ति। प्रथमे 11 श्लोकानाम् अध्ययनं समाप्तम्। अहं तान् पारायणं करोमि, सर्वे म्यूट् भवन्तु एवं शृण्वन्तु। यदा पुस्तकं वा किमपि सम्यक् समीपे अस्ति चेत् तत् दृष्ट्वा वदतु। कविः पार्वती परमेश्वरौ प्रणम्य अयं प्रबन्धस्य लेखनम् आरम्भं करोति। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। किमर्थं सः प्रणमति? शब्दस्य अर्थस्य सम्यक् ज्ञानं भवेत्। यतोहि अहम् एतत् महत् कार्यं कर्तुं गच्छामि, मम आवश्यकता वर्तते यस्य शब्दस्य भण्डारः, तस्य अर्थस्य भण्डारः सम्यक् रीत्या मम समीपे सकाशं भवेत्। एतेन कारणेन अहम् उमामहेश्वरं प्रणमामि इति सः वदति। द्वाभ्यां श्लोकाभ्यां सः स्व अहङ्कारं परिहरति। सः किं वदति? क्व सूर्यप्रभवो वंशः क्व चाल्पविषया मतिः तितिर्षुर्दुस्तरं मोहात् उडुपेनास्मि सागरम्। सः किं वदति? कुत्र रघुवंश, महान् रघुवंश, सूर्यात् प्रभवति अयं वंशः, परन्तु अहम् एक मन्दः कवि, एक लघुकविः अस्मि। मम सामर्थ्यमेव नास्ति यत् अहं रघुवंशस्य वर्णनं कर्तुं शक्नोमि इति सः वदति। सः वदति मम स्थितिः कथं भविष्यति, यथा केनचित् पुरुषः, केनचित् जनः महासागरं, दुस्तरं महासागरम् अस्ति, एक लघुनौकया तब महासागरं तरितुम् इच्छति, तादृशम् एव मम गतिः भवति। अहं जानामि सर्वे माम् उपहसेयुः, परन्तु अहम् एतत् महत् कार्यं कर्तुं गच्छामि। किमर्थं गच्छामि? मन्दः कवियशः प्रार्थी गमिष्याम्युपहास्यतां प्रांशुलभ्ये फले लोभाद् उद्बाहुरिव वामनः। सः वदति अहं जानामि, यदा अहम् एतत् कार्यं करोमि, महाकाव्यं लिखामि चेत् सर्वे मां महाकविः इति नाम्ना वदेयुः, मां सर्वे जानीयुः यत् कालिदासः महाकविः अस्ति। परन्तु अस्मात् लोभात् कारणेन अहं कर्तुं गच्छामि। मम परिस्थितिः कथं भवति? प्रांशुलभ्ये फले लोभात्। उन्नतवृक्षः अस्ति, तस्याम् उन्नतायां शाखायाम् एकं फलं लम्बमानम् अस्ति।
अहं वामनः खर्वः अस्ति, तथापि अहं मम हस्त उद्बाहुः कृत्वा अहं तं लब्धुं प्रयत्नं करोमि। अहं जानामि सर्वे माम् उपहसन्ति, यत् कथं वा एवं शक्यते यत् भवान् हस्तम् उन्नीय फलं स्वीकर्तुं शक्नोति वा? न शक्नोति, परन्तु अहं प्रयासं कर्तुम् इच्छामि। सः वदति, मम एवं प्रयासः सफलो न भवेयुः, न भवेत्, परन्तु तथापि अहं जानामि यत् बहुभिः कविभिः एतस्मिन् वंशे वंशस्य उपरि काव्यानि रचितानि। अतः सः लिखति, अथवा कृतवाग्द्वारे वंशेऽस्मिन् पूर्वसूरिभिः मणौ वज्रसमुत्कीर्णे सूत्रस्येवास्ति मे गतिः। स वदति, मम अयं संसारः सुलभतरः अपि भवितुं शक्यते। किमर्थं शक्यते? अन्य कविभिः, वाल्मीकि आदिमुनिनः मुनयः सर्वे तैः काव्यानि रचितानि सन्ति, तानि काव्यानि मया पठितानि सन्ति। अतः अहं किञ्चित् जानामि, अस्मिन् वंशविषये किञ्चित् जानामि। अतः यथा रन्ध्रकृते मणौ सूत्रस्य गति सरलो भवति, तादृशम् एव मम सञ्चारः अपि अस्मिन् वंशे सरलतरः भवति इति सः वदति। यदा मणिमाला अस्ति खलु, मणीनां माला, मणौ रन्ध्रं करणीयम्, अन्यथा सूत्रस्य गति न भवति। वयं सूत्रं प्रवेशयितुं न शक्नुमः। अतः रन्ध्रं करणीयम्। केनचित् पूर्वं वाग्द्वारैः रन्ध्रं कृतम्। एतस्मिन् वंशस्य विषये किञ्चित् लिखितम् अस्ति, रामायणे वा अन्य कोऽपि नाटके वा काव्येषु वा किञ्चित् लिखितम् अस्ति। अतः तान् स्वीकृत्य अहम् एतत् महाकार्यं कर्तुं गच्छामि। अहं जानामि सुलभं भवितुं शक्यते केन कारणेन, यतोहि मणौ अस्ति। मणौ यदा सूत्रस्य गति सरलो भवति, तादृशमेव अस्मिन् वंशे मम गतिः अपि सरला भवति इति सः वदति। इदानीं पञ्चसु श्लोकेषु सः रघूणां गुणान् वर्णयति। सः एकस्मिन्नेव क्रियापदं भवति, एकेनैव क्रियापदेन वयं पञ्चानां श्लोकानाम् अन्वयं कुर्मः। सः किं वदति? सोऽहमाजन्मशुद्धानाम् आफलोदयकर्मणाम् आसमुद्रक्षितीशानाम् आनाकरथवर्त्मनाम्। सः किं वदति? सोऽहम्, एतावत् पर्यन्तं यत् मया उक्तं तादृशम् अहम् आजन्मशुद्धानां, जन्म आरभ्य ये शुद्धाः सन्ति तेषाम्, आजन्मशुद्धानाम् आफलोदयकर्मणां, यावत् पर्यन्तं फलस्य उदयः न भवति तावत् पर्यन्ते ते कार्यरताः आसन्, तेषां या आफलोदयकर्मणाम् आसमुद्रक्षितीशानां, समुद्रपर्यन्तं समुद्र अभिवाप्य तेषां राज्यम् आसीत्, तेदृशानाम् आनाक रथवर्त्मनां। नाक इत्युक्ते स्वर्गः, वर्त्मना इत्युक्ते मार्गः। स्वर्गपर्यन्तं तेषां मार्गाः आसन्, ते रथं स्वीकृत्य गन्तुं शक्नुवन्ति, प्रभवन्ति स्म तस् स्वर्गे। अतः ते कविः वदति, आसमुद्रक्षितीशानाम् आनाक रथवर्त्मनाम्। इदानीं सः वदति, यथा विधिहुताग्नीनां, यथा कामार्चितार्थिनां, यथा पराधदण्डानां, यथा कालप्रबोधिनां। बहु उत्तमः श्लोकः। यथा विधिहुताग्नीनां, बाल्यकालतः ते सर्वैः विधैः हुतः, ते अग्निं हुतः, परन्तु वेदे ये
किञ्चित् दत्तानि सन्ति, यत् मन्त्राणि सन्ति, किञ्चित् क्रिया अस्ति, यत् एतादृशं करणीयम् इति, तादृशमेव ते कर्तुं प्रभवन्ति स्म। अहं राजा अस्मि, अहं किमपि कर्तुं शक्नोमि इति तेषां मनसि नासीत्। वेदानुसारेण यत् किमपि दीयते तादृशमेव ते अग्निं होमयागं कृतम्। अतः यथा विधिहुताग्निनां विधिम् अनतिक्रम्य, अकॉर्डिंग टू द प्रोसेस, विधिम् अनतिक्रम्य ते अग्निनां हुतः, यथा कामार्चितार्थिनां, ये तेषां समीपे आगत्य किमपि याचनां कुर्वन्ति स्म, तेषां यथा मनस्यात् यथा कामं दानं तैः कृतः। यथा कामार्चितार्थिनां यथा अपराधदण्डानां, यावत् अपराध तावत् दण्डः एव। मम जनः अस्ति, अतः न्यूनं दण्डं विदधामि इति न। दण्डः समानं तर्हि जन कोऽपि भवेत्, दण्डः समानमेव भवेत् यथा अपराधः समानं भवति। तादृशमेव मम जनः अस्ति वा अन्य जनः अस्ति, अनयोः कोऽपि भेदः न ते कुर्वन्ति। अतः यथा अपराधदण्डानां यथा कालप्रबोधिनाम् अत्र अर्थद्वयम्। अत्र प्रभाते से प्रातःकाले उत्थाय स्वकीयकार्याणि समाप्य राज्यकार्याणि आरम्भं कृतम्। ते कुर्वन्तः सन्ति। यथा कालप्रबोधिनां यथा आरम्भं ते कृतं, तैः कृतं, तस्य उदयो अपि भवति। तावत् एकनिमिषं को होस्ट करणीयं खलु। एकनिमिषं भगिनी, कुत्र अस्ति? न द्रष्टुं शक्नोमि। अस्तु अस्तु अस्तु, कुत्र आसम्? यथा कालप्रबोधिनां, प्रबोध अस्य अर्थद्वयं भवति। प्रातः काले उदयः, यथा वयं सर्वे प्रातः काले शयनादनन्तरं वयम् उत्तिष्ठामः, तादृशमेव उदयः भवति। एतावत् पर्यन्तं मया किमपि न कृतं शेर्। अहं यदा आवश्यकता भवति तदा शेर् करोमि, चिन्ता मास्तु। अत्र रिविजनम् एव करोमि। अतः यथा प्रबोधिनाम् इत्युक्ते मोक्षः अपि भवति। यथा समये ते मोक्षम् अपि अधिगन्तवन्तः, तो मोक्षम् अपि ते प्राप्तवन्तः। एतस्य अर्थः एवम्। इदानीं चतुर्थी विभक्तेः सम्यक् प्रयोगः ते कालिदासेन कृतम्। अहं वदामि, सर्वैः समीपे अस्ति खलु। त्यागाय सम्भृतार्थानां, सत्याय मितभाषिणां, यशसे विजिगीषूणां, प्रजायै गृहमेधिनां, ते धनस्य सञ्चयनं कृतं। यथा अन्य ते राजानः सन्ति खलु, ते धनस्य आवश्यकता वर्तते, प्रजार्थम् एव वर्तते। परन्तु प्रजाय लाभकारी भवन्तु, प्रजायाः कृते किमपि सुलक्षाणि कार्याणि ते कर्तुं प्रभवन्ति स्म। अतः धनस्य आवश्यकता अपि वर्तते। तेषां कारणेन ते धनस्य सञ्चयनम् अपि कुर्वन्ति, परन्तु ते स्वकीयं पक्षे न कुर्वन्ति, अन्येभ्य एव कुर्वन्ति। यथा अस्माभिः पूर्वस्मिन् श्लोके दत्तं दृष्टम् अस्ति। यथा कामार्चितार्थिनां, यथा कामं ये कोऽपि आगच्छति तेभ्यः ते यथा कामं ते ददति। स्वकीयं लाभाय वा भोगाय किमपि नास्ति, सर्वे प्रजाभ्य एव ते दानं कुर्वन्ति स्म। त्यागाय सम्भृतार्थानां, सत्याय मितभाषिणां, सर्वदा सत्यं वदन्ति। अस्तु, मितभाषिणः ते सन्ति। यथा वयं जल्पयामः, वार्तालापं कुर्मः,
तर्हि किञ्चित् मिथ्य वचनान् किञ्चित् अर्थ भवितुं शक्यते। अहं मिथ्यमपि भवितुं मिथ्यापि वक्तुं शक्नोमि। अतः ते मितभाषिणः सन्ति। यथा आवश्यकता अस्ति तावत् पर्यन्तम् एव ते वदन्ति। सत्यवचनाम् एव ते वदन्ति। अतः सत्याय मितभाषिणां यशसे विजिगीषूणां ते जेतुं प्रभवन्ति। ते सर्वदा उत्सुकाः सन्ति यत् अहम् इतस्ततः ये राज्यान् सन्ति अहं तस्मिन्नुपरि अहं विजयं प्राप्नोमि। तेषां मनसि आसीत्, परन्तु केन कारणेन ते प्रभवन्ति? यशस्से, केवलं यशप्राप्त्यर्थं, न तु धनसञ्चयार्थं। ते सर्वे राज्यं कुर्वन्ति, चक्रवर्तिनः ते सर्वे सन्ति, परन्तु यशसे एव, कीर्त्यै एव ते विजयं प्राप्तुं प्रभवन्ति स्म। अस्तु, प्रजायै गृहमेधिनां ते गृहमेधिनां ते विवाहमपि कुर्वन्ति, परन्तु भोगाय न कुर्वन्ति, यत् केवलं प्रजा प्राप्त्यर्थम् एव ते कुर्वन्ति। यत् कुटुम्बस्य वा विवाह जीवनस्य उपयोगं कथं करणीयं, सम्यक् रूपेण करणीयं, यावत् प्रजा न भवति तावत् पर्यन्तं करणीयम्, एतादृशं तेषां मनस्सु भावः आसन्। अस्तु, प्रजायै एव ते विवाहं कुर्वन्ति स्म। अतः त्यागाय संभृतार्थानां, सत्याय मितभाषिणां, यशसे विजिगीषूणां, प्रजायै गृहमेधिनाम्। इदानीं पश्यन्तु, सप्तमी विभक्तेः प्रयोगः पश्यन्तु। शैशवेभ्यस्तविद्यानां यौवने विषयेषिणां, वार्धके मुनिवृत्तीनां, योगेनान्ते तनुत्यजाम्। उत्तमः श्लोकः। शैशवे सर्वविद्याः अभ्यस्ताः, शास्त्रविद्या, शस्त्रविद्या, दण्डविद्या, यत् कोऽपि विद्या, या विद्या अस्ति, सर्वाः विद्याः तैः अधीताः, पारङ्गताः अभवन् ते सर्वे राजानः। अनन्तरं यथा यौवनकालं सम्प्राप्ते यथा तेन भोगमपि ते कृतं, राज्यशासनमपि कृतं। यदा तेन तैः विवाहः जातः, तर्हि विषयाणाम् उपभोगमपि ते सम्यक् रीत्या कृतम्। इदानीं वार्धके मुनिवृत्तीनां, यदा तस्य वयः अग्रे जातः, 50 वर्षानन्तरं वानप्रस्थाश्रमे ते यदा ते आगतवन्तः, तस्मिन् समये तेषां वृत्तिः कथम् आसीत्? वृत्तिः मुनीना सदृशवृत्तिः आसीत्। कथं वा प्रजानां कृते किमपि कर्तुं शक्नोमि? मम प्रजाः कथं तस्याः उद्धारो भवति? एतस्मिन्नेव विचारः ते संलग्नाः भवन्ति सर्वत्र। प्रजानाम् उद्धारः कथं भवति, प्रजानां परिपालनं कथं करणीयम्, एतस्मिन् विषये एव ते चिन्तिताः भवन्ति। अतः वार्धके मुनिवृत्तीनाम्, अन्ते योगेन तनुत्यजाम्। अन्ते यदा ते जानन्ति यत् मम कार्यं समाप्तम्, अस्मिन् भूमौ समाप्तं भवति, यथा मया गन्तव्यं भवति, स्वकीयम् एव समाधि अवस्थायामेव स्वेषां देहत्यागं कुर्वन्ति स्म। योगेनान्ते तनुत्यजाम्, तादृशानां रघूणाम् अन्वयम् अहं वक्ष्ये इति कालिदासः वदति। इदानीं नवमे श्लोके सः एकं क्रियापदं ददाति अस्माकम्। रघूणाम् अन्वयं वक्ष्ये, तनुवाग्विभवोऽपि सन्, तद्गुणैः कर्णमागत्य चापलाय प्रचोदितः। मया तेषां गुणाः श्रुताः, एतादृशः गुणाः मया श्रुताः, तैः अहं प्रेरितो सन् अहं चापलाय, विना विचिन्त्य अहम् एतत् कार्यं कर्तुं गच्छामि।
मया पूर्वं किञ्चित् चिन्ता न कृता यत् अहं कथं वा लेखिष्यामि वा न, परन्तु यथा यावत् मया श्रुता तथा एव मया लेखितव्यम् इति मम मनसि भावः उत्पन्ना, तथा अहं लेखितुं प्रभवामि। अतः कालिदासः वदति, रघूणाम् अन्वयं वक्ष्ये तनुवाग् विभवोऽपि सन्। मम वाक् विभवः, वाक् वाक् शक्तिः बहु न्यूना अस्ति, कृशा अस्ति, अल्पा अस्ति, तथापि अहं तैः गुणैः प्रेरितो सन् अहं एतत् महत् कार्यं कर्तुं गच्छामि। इदानीं सः वदति, मम अयं प्रबन्धः के पठेयुः? सर्वे पठितुं शक्नुवन्ति, परन्तु सम्यक् अस्ति वा असम्यक् अस्ति, तस्य गुणदोषानां विवरणं विवेचनं के कर्तुं शक्नुवन्ति? एतस्मिन् विषये सः वदति, तं सन्तः श्रोतुमर्हन्ति सदसद्व्यक्तिहेतवः, हेम्नः संलक्ष्यते ह्यग्नौ विशुद्धिश्यामि कापि वा। मम एनं प्रबन्धं सन्तपुरुषाः एव पठेयुः इति मम इच्छा अस्ति। ये सद असत अनयोः मध्ये ये पार्थक्यं कर्तुं शक्नुवन्ति ते एव मम एतत् प्रबन्धविषये स्वकीयान् विचारान् प्रदर्शयितुं शक्नुवन्ति, यत् कथम् अस्ति मम प्रबन्धः इति। यथा वयं कोऽपि चलचित्रं अस्ति तत्र बाक्स् आफीस् मध्ये रिलीस् भवति, एक-द्वे दिने मध्ये एव वयं सर्वतः वयं सन्देशान् प्राप्नुमः खलु, कथं बहु उत्तमं चलचित्रम् अस्ति वा तस्य स्तरं न्यूनातिन्यूनम् अस्ति, अस्माभिः द्रष्टव्यं वा न द्रष्टव्यं, बाक्स् आफीस् निर्णयं करोति। तादृशमेव कवि कालिदासः वदति, सदसद्व्यक्ति हेतवः, ये सत् च असत् च अनयोः भेद कर्तुं शक्नुवन्ति, ते व्यक्तिः एव मम प्रबन्धः पठेयुः अथवा तस्य उपरि निर्णयं कर्तुं शक्नुवन्ति। अस्तु, इदानीं सः एकम् उदाहरणं ददति। स्वर्णस्य विशुद्धता कथं वयं प्राप्नुमः, कथं ज्ञायते? अग्नौ एव ज्ञायते। अतः एकम् उदाहरणम् अत्र ददाति। हेम्ना संलक्ष्यते यज्ञो विशुद्धिश्यामि कापि वा, यावत् पर्यन्तं यदा वयं स्वर्णस्य विशुद्धि ज्ञातुम् इच्छामः, तथा तस्मिन् समये वयं स्वर्णम् अग्नौ क्षिपामः खलु। अग्निना एव वयं ज्ञातुं शक्नुमः। अग्निः एव तस्य एकः यत् साक्षिः भूतः भवति, यत् शुद्धः अस्ति वा म्लानम् अस्ति, किञ्चित् मिश्रणं क्रियमाणमस्ति अत्र। अतः स वदति, हेम्नः संलक्ष्यते ह्यग्नौ विशुद्धिश्यामि कापि वा इति सः वदति। इदानीम् 11 श्लोकेन सः अस्य वंशस्य वर्णनम् आरब्धमानमस्ति। वैवस्वतो मनुर्नाम माननीयो मनीषिणाम्, आसीन्महीक्षितामाद्यः प्रणवश्छन्दसामिव। सः किं वदति? स्क्रीन् शेर् करोतु। करोमि, चिन्ता मास्तु। एतानि सर्वाणि श्लोकानि अस्माभिः पूर्वं पठितानि सन्ति। इदा नूतनं श्लोकम् अहम् आरम्भं करोमि, शेर् करोमि, चिन्ता मास्तु। वैवस्वतो मनुर्नाम माननीयो मनीषिणाम्, आसीन्महीक्षितामाद्य प्रणवश्छन्दसामिव। स वदति,
वैवस्वतः इति नाम्ना सूर्यस्य पुत्रः अभवत्। तस्य नाम मनुः इति। सः कीदृशः आसीत्? माननीयः, मनीषिणां माननीयः। मनीषा इत्युक्ते प्रज्ञा। ये प्रज्ञावन्तः सन्ति तेषु माननीयः, अग्रगण्यः अग्रगण्यः आसीत्। महीक्षिताम् आद्यः, प्रथमम् एव। महीं क्षीयन्ते इति महीक्षितम्। क्षीयन्ति इत्युक्ते निवसन्ति स्म, राज्यशासनं कुर्वन्ति स्म। तेषाम् आद्यः, प्रथमम् एव राजः अथवा प्रथमम् एव सः जनः अस्मिन् भूमौ जातः इति सः वक्तुं शक्नोति। वयं सर्वे मनुवंशीयाः मानवाः सन्ति खलु स्मः। अतः प्रथमम् अस्माकं प्रथम पुरुषः एव मनुः इति वयं वक्तुं शक्नुमः। आसीन् महीक्षिताम् आद्यः प्रणवः छन्दसाम् इव। छन्दस इत्युक्ते वेदानां। वेदानां प्रथमम् अक्षरं किम्? ओम, प्रणवः। तादृशमेव महीक्षिताम् आद्यः मनुः आसीत् इति अर्थः। एतावत् पर्यन्तं यान् श्लोकान् अस्माभिः अधीतवन्तः, अस्माभिः तस्य रिविजनं कृतम्। एतावत् पर्यन्तं कापि शङ्का अस्ति वा? न महोदय। उत्तमम्। इदानीं शेर् करोमि, चिन्ता मास्तु। सर्वे द्रष्टुं शक्नुवन्ति खलु? एकनिमिषं मह्यं ददातु। अस्तु, सर्वे द्रष्टुं शक्नुवन्ति इति मन्ये। आम्। तदन्वये शुद्धिमती प्रसूतः शुद्धिमत्तरः दिलीप इति राजेन्दुरिन्दुः क्षीरनिधाविव। पुनः एकवारं वदामि। तदन्वये शुद्धिमती प्रसूतः शुद्धिमत्तरः दिलीप इति राजेन्दुरिन्दुः क्षीरनिधाविव। अत्र सः वदति अन्वयः। अत्र अन्वयस्य अर्थः भवति वंशः। तस्मिन् वंशे, यथा एतावत् पर्यन्तं वयं रघूणां वंशविषये किञ्चित् चर्चा कृता, तं वंशं प्रति, तस्मिन् वंशे, तस्मिन् शुद्धिमान् वंशे इति वक्तुम् इच्छति। वंशः तु शुद्धिमान् एव। तस्मिन् शुद्धिमति वंशे इतोपि शुद्धिमत्तरः, पवित्रतरः दिलीपस्य जन्म अभवत् इति सः वक्तुम् इच्छति। तदन्वये शुद्धिमति, शुद्धि अस्य अस्ति इति शुद्धिमत् शब्दस्य प्रथमा विभक्तौ शुद्धिमान् पुल्लिङ्ग् शब्दः भवति। शुद्धिमान् वंशः, शुद्धिमान् अन्वयः, तस्य सप्तमी विभक्ति शुद्धिमति अन्वये। तस्मिन् शुद्धिमति अन्वये ततोपि शुद्धिमत्तरः, पवित्रतरः दिलीप इति नाम राजा प्रसूतः, जन्म अलभत। कीदृशः सः आसीत्? वयं जानीमः खलु, क्षीरनिधेः मथनं जातं खलु। There was a churning of the Kshiranidhi and many things came out of it. Lakshmihi, Airavataha, Uchchaishrawaha, Kamadhenuः, तथा चन्द्रः अपि। एतानि सर्वाणि वस्तूनि क्षीरनिधौ एव आगच्छति, प्रभवन्ति। क्षीरनिधि तो पवित्रा एव अस्ति, तथापि चन्द्रः इतोपि पवित्रतरः आसीत्। More shining than the Kshiranidhi itself.
That is what he wants to say. So, according to, so the Raghuvamsha was Pavitra, but Dilipa was the Pavitra Taraha of this Vamsha. Etavad Paryantam ye jataha rajanaha तेषु पवित्रतरः पवित्रतमः एतावत् पर्यन्तं दिलीप इति नाम्ना राजानः जन्म अभवत् कीदृशः स आसीत् राजा राजेन्दुः राजा इन्दुः इव उपमान उत्तरपद कर्मधारय समासः राजा इन्दुः इव इन्दुः इत्युक्ते चन्द्रमा तस्य कथं वर्णनम् अभवत् यथा क्षीरनिधेः इन्दोः उदयो जातः तादृशम् एव शुद्धिमती अस्मिन् रघुवंशे दिलीपस्य अपि उदयो जातः अवगच्छन्ति वा एतावत् पर्यन्तं कापि शङ्का अस्ति न महोदय यदा अस्ति चेत् पृच्छन्तु अस्तु कोऽपि मां साहाय्यं करोति वा पदच्छेदः करणीयः अहं का करोमि करोति अहं करोतु करोमि करोतु तत् अन्वये शुद्धिमती प्रसूतः शुद्धिमत्तरः दिलीपः इति राजेन्दुः राजेन्दुः इन्दुः क्षीरनिधौ इव उत्तमं क्षीरनिधौ इव उत्तमं तद् अन्वये सन्धि अपि वक्तुं सन्धि वदतु सन्धि तदन्वये तत् अधिकम् अन्वये जश्वसन्धि and दिलीपः विसर्गस्य लोपः अत्र तत् किं कारणेन आगतः तत् प्रातिपदिकं तु तदेव अस्ति खलु किं महोदय प्रातिपदिकं किं तद् शब्दस्य तदेव तद् दकारान्त शब्द ओके अस्तु महोदय तत् and क्षीरनिधौ अधिकमिव यान्तवान्त सन्धि उत्तमम् and इतोपि राजेन्दुः अधिकम् इन्दुः विसर्गस्य रेपसन्धि उत्तमम् and प्रसूतः शुद्धिमत्तरः विसर्गस्य सकारादेशः and शुत्वसन्धि शुत्वम् उत्तमम् अत्रापि एकम् इतोपि अधिकम् अस्ति एका सन्धि अस्ति दिलीप अधिकम् इति अहं पूर्वमेव उक्तं महोदय विसर्गस्य लोपः उत्तमं मया न श्रुतं भगिनी क्षम्यताम् उत्तमं भगिनी तदन्वये शुद्धिमती प्रसूतः शुद्धिमत्तरः दिलीपः इति राजेन्दुः इन्दुः क्षीरनिधौ इव अत्र तदन्वये मयापि तत् अधिकम् अन्वये कृतम् अस्ति परन्तु आवश्यकता नास्ति तत्र राजेन्दु रिन्दुः अत्र विसर्गस्य रेफादेश यान्तावान्ता सन्धि प्रसूतः अधिकं शुद्धिमत्तरः विसर्गस्य सकारादेशः अधिकं शुत्वम् सन्देहः अस्ति वा न महोदय यथा एकवारं पठतु सामान्यार्थ आङ्ग्लभाषायाम् अर्थः अपि मया लिखितं कृपया पठतु
उषा भगिनी हाँ जी, हाँ जी। सामान्यार्थः पठतु कृपया। सामान्य अर्थः यथा क्षीरसागरे चन्द्रः जातः तथैव दोषरहिते मनोः वंशे निष्कलङ्कः दिलीप नाम्ना प्रसिद्धः राजा जातः या अभवत्। उत्तमम्। आङ्ग्लभाषायां इंग्लिश वदतु। में King Dilipa, born in the Surya Vansha, was a pure one, just like the moon in the ocean of milk. उत्तम। इसका अगर हिंदी हाँ, आप कर दीजिए, हिंदी आप ही बता दीजिए अभी। जैसे जैसे वो मतलब कि वो सूर्य पुत्र मनु के वंश उज्जवल वंश से थे, तो क्षीर सागर में जैसे सबसे उत्तम था चंद्रमा, उसकी रोशनी बहुत ही वो थी, तो अत्यंत पवित्र और चरित्र वाले राजाओं में सबसे श्रेष्ठ थे वो, सबसे श्रेष्ठ पैदा हुए। अत्र पश्यन्तु, ये सर्वे राजानः, रघुराजानः ते सर्वे सूर्यवंशिनः सन्ति खलु, परन्तु अस्य तस्य सदृशता केन सह कृता? चन्द्रेण सह कृता। किमर्थं? चन्द्रेण सह किमर्थं कृतम्? क्योंकि वो क्षीर सागर से उत्पन्न हुए थे, जैसे चंद्रमा की बहुत ज्यादा ही पवित्र और वो तो सूर्यवंशी थे, उसको प्रभाव की क्या जरूरत है? वो खुद प्रभावशाली थे, उसको तो रोशनी की भी आवश्यकता नहीं थी, उसको तो खुद प्रभावशाली थे। ये उसको मतलब वो कंपेयर कर रहे हैं, कंपैरिजन कर रहे हैं। जैसे सूर्य में क्या है, एक आभा होती है, वो ओज होता है, एक तेज होता है, लेकिन चंद्र में क्या होता है, एक सौम्यता होती है, एक सौंदर्य होता है। सो केवलं ते रघुराजानः प्रभाववन्तः सन्ति आसन्, तेजवन्तः अपि आसन्, परन्तु सौम्याः अपि आसन्, सौन्दर्यारूपवन्तः अपि आसन्। अतः चंद्रेण सह अस्य तुलना क्रियते। जी जी, धन्यवाद। उत्तम। हाँ, वाक्य विश्लेषणं विभक्ति। रीटा भगिनी वदति वा? आम, तत् अन्वये सप्तमी विभक्ति। हाँ, इसमें आपको सबसे पहले विभक्ति कौन सी है और क्रियापद कौन सा है वो आपको देखना है। इसके बेसिस पर हम लोग अन्वय करेंगे। प्रसूतः क्रियापदः, शुद्धिमती कर्ता। ध्यान से सोचिए आप। ना, प्रथमा विभक्ति में कौन कौन से पद हैं, द्वितीय विभक्ति में, तृतीय विभक्ति में, ऐसे विभक्ति अनुसार आप करिए पहले। दिलीपः, दिलीपः कानि कर्ता। कानि पदानि प्रथमा विभक्तौ सन्ति, कानि कानि पदानि द्वितीया तृतीया वा सप्तमी विभक्तौ सन्ति इति वक्तव्यम्। क्रियापदं किम् इति वक्तव्यम्। शुद्धिमती, दिलीपः, राजेन्दुः, इंदुः, क्षीरनीता इव। हाँ, पुनः एकवारं वदतु। दिलीपः, प्रथमा विभक्तौ कानि कानि पदानि सन्ति वदतु। प्रसूतः,
प्रसूतः शुद्धिमत्तरः दिलीपः राजेन्दुरिन्दुः आम् अस्तु इदानीं अन्यासु विभक्तिषु तत् अन्वये तत् सर्वनाम अन्वये सप्तमी विभक्ति शुद्धिमती शुद्धिमत्तरः प्रसूतः वदति वा? हाँ क्रियापद अद्यार्थ अस्ति। अध्याहर्तव्यं। तर्हि क्रियापद अध्याहरन्तु। हाँ तर्हि करोतु। अध्याहर्तव्यं तर्हि करोतु। शुद्धिमती शुद्धिमता दिलीपितो इव अस्ति अस्ति आसीत् आसीत् आम् आसीत् आसीत् इति क्रियापदम् अस्माभिः स्वीकृतम्। आम्। इदानीं प्रथमा विभक्तौ कानि कानि पदानि सन्ति वदतु। प्रसूतः शुद्धिमत्तरः दिलीपः राजराजेन्दुः नहीं राजेन्दुः इन्दुः। राजेन्दुः इन्दुः। हाँ इदानीं सप्तमे विभक्तौ अन्वये शुद्धिमती क्षीरनिधौ निधौ क्षीरनिधि इकारान्त पुल्लिंग शब्द। क्षीरनिधौ सप्तमी एकवचन इव अव्ययः अव्ययम् अव्ययम्। इदानीम् आकांक्षा चित्रं पश्यन्तु। अभवत् अथवा आसीत्। अभवत् इति मया स्वीकृतम्। अभवत्। इदानीम् एकमेकं कृत्वा वदतु कः अभवत्। तत् अन्वये तत् शुद्धिमति अन्वये तदन्वये वक्तुं शक्नुमः। तद् शुद्धिमति अन्वये तदन्वये शुद्धि दिली शुद्धिमति अन्वये राजा इंदुः नहीं शुद्धिमति अन्वये दिलीपः इति राजेन्दुः इंदुः क्षीरनिधौ अभवत्। विना द्रष्टुं वदतु। एकं दृष्ट्वा आवश्यकता नास्ति। द्रष्टुं वदतु। एतमेव वदतु। विहाय एव वदतु।
तन्वये शुद्धिमति प्रसूतः शुद्धिमत्तरः दिलीपः इति राजेन्दुः इन्दुः क्षीरनिधौ इव आसीत् अभवत् अभवत् तद शुद्धिमति अन्वये अथवा तदन्वये शुद्धिमति हाँ शुद्धिमत्तरः दिलीप इति राजेन्दुः इंदु क्षीरनिधौविव प्रसूतः अभवत्। सत्या भगिनी एकवारं वदतु कृपया। महोदय अन्वयं करोतु कृपया। शुद्धिमति तदन्वये प्रसूतः शुद्धिमत्तरः दिलीपः इति राजेन्दुः इन्दुः क्षीरनिधौ इव। Right. We have to place Indu somewhere in relation to the Kshiranidhi. यथा क्षीरनिधौ इंदुः आसीत् तादृशमेव अस्मिन् वंशे अस्मिन् शुद्धिमति वंशे राजेन्दुः दिलीप इति राजेन्दुः प्रसूतः इति प्रसूतः आसीत् प्रसूतः अभवत्। अवगच्छन्ति वा सर्वे? शंका अस्ति वा अत्र? प्रसूतार्थं किम्? जन्म अभवत् जन्म जातः। He was born. अवगन्तुं शक्नुवन्ति वा? प्रश्नः अस्ति? तदन्वये शुद्धिमति प्रसूतश्शुद्धिमत्तरः दिलीप इति राजेन्दुरिन्दुः क्षीरनिधाविव। इदानीं वयम् अन्वयं कुर्मः। आकांक्षा अस्माभिः कृता प्रसूतः अभवत्। कः प्रसूतः? दिलीपः प्रसूतः। दिलीपः कुत्र प्रसूतः अथवा कस्मिन् वंशे प्रसूतः? तदन्वये तद्वंशे। कीदृशे अन्वये? शुद्धिमति अन्वये दिलीपः प्रसूतः। शुद्धिमान् अन्वयः तस्मिन् शुद्धिमति अन्वये दिलीपः प्रसूतः। पुनः कीदृशः दिलीपः? राजेन्दुः राजा इंदुः इव। कः इव? क्षीरनिधौ इंदुः इव दिलीपः प्रसूतः। अवगच्छन्ति वा? शुद्धिमति इति शुद्धिमत् शब्दस्य सप्तमी विभक्ति। शत्रन्त प्रत्यय। हाँ शुद्धिमत् न शत्रंत प्रत्यय न मतु प्रत्ययंत शब्द तद्धितांत शब्द। शुद्धि अस्य अस्ति इति शुद्धिमत्। हाँ इदानीं पश्यन्तु। शुद्धिमति तदन्वये निर्मले तस्मिन् वंशे मनोः कुले शुद्धिमत्तरः पवित्रतरः इतोपि अधिकं पवित्रम् अतिशयेन शुद्धिमान् दिलीपः इति राजेन्दुः। दिलीपः नामकः राजश्रेष्ठः क्षीरनिधौ इंदुः इव। क्षीरसागरमथनावसरे चन्द्रः इव। यथा क्षीरसागरस्य मथनम् अभवत् तस्मात् चन्द्रस्य उदयः जातः तादृशमेव अस्मिन् रघुवंशे दिलीपस्य अपि उदयो जातः प्रसूतः जातः जन्म अलभत्। अस्तु भावार्थः दक्षा भगिनी एकवारं भावार्थं पठतु। आं महोदय। सूर्यपुत्रः वैवस्वतः। दक्षा भगिनी पठति। स्तुत्या भगिनी दक्षा भगिनी। सूर्यपुत्रः वैवस्वतः
नामकः मनु तद्वंशस्य आद्यः राजा आसीत् यथा प्रणवः वेदानाम् आद्यः भवति। इतोपि अस्ति वैवस्वतमनोः पवित्रे वंशे अतिपवित्रः दिलीपः नामकः श्रेष्ठः राजा तथा जातः यथा क्षीरसागरे चंद्रः उत्पन्नः। वैवस्वतमनोः पवित्र वंशे अतिपवित्र दिलीपः नामकः श्रेष्ठः राजा तथा जातः यथा क्षीरसागरे चंद्रः उत्पन्नः। क्षीरसागरस्य मथन समये कौस्तुभमणि कामधेनु कल्पतरु ऐरावत उच्चैश्रवा प्रभृतयः आविर्भूताः। यथा चंद्रः स्वयं उज्ज्वलतरः तस्य उत्पत्ति स्थलं क्षीरनिधि अपि पवित्रं तथैव पवित्रे मनुकुले पवित्रतरः दिलीपः जन्म अलभत इत्यर्थः। उच्चेश्वरस्य इत्युक्ते किं महोदय? उच्चैश्रवा, there was a horse named Uchcheshrava. The Pratipadikam will be Uchcheshravas. Sakaranta Shabda. Uchcheshrava is a name of a horse. ये राजा दिलीप अस्ति आसीत् तत्र रघुवंशे मतलब कि कुले जन्म नहीं समझ में आया मुझे। दिलीप राजन आसीत् रघुकुल वंशे तो हाँ रघुकुल वंशे तस्य जन्म जातः। आविर्भूत इत्युक्ते किं महोदय? आविर् It's a better way of putting taken the birth. It's like Udbhavati. It is like that. Pradurbhavati. Tasya pradurbhavah jatah. व्याकरणांशाः समासस्य वयं पश्यामः। तदन्वये सत्या भगिनी वदति वा? तदन्वये इसी अस्ति। तदन्वय शब्दस्य प्रथमा विभक्ति न समस्तपदमस्ति। तदन्वये समस्तपदस्य विग्रहवाक्यं वक्तव्यम्। विग्रहवाक्यं तत् अधिकम् अन्वये। किमर्थं तत् अधिकम् अन्वये? यदा विग्रहवाक्यं करोति चेत् तद् भवति वा? तदन्वये तस्य विभक्ति का भवेत्? सप्तमी विभक्ति एकवचनं। तर्हि तद् शब्दस्य प्रथमा विभक्तिः तकारान्तः तद् शब्दस्य प्रथमा विभक्ति एकवचनं। हाँ, परंतु कः विभक्ति का? What is the विभक्ति रूपम of तद् शब्द? पुल्लिंग शब्द पुल्लिंगम। हाँ, but what is the विभक्ति? What is the रूप? प्रथमा विभक्ति। रामः रामौ रामाः राम शब्दस्य विभक्ति रूपाणि। So तद् शब्दस्य रूपाणि एकवचनम्। अकारान्तः तकारान्तः पुल्लिङ्गः। What is the रूपम? तत्तेतानि सह तौते ताते ओके सह अन्वयः तदन्वयः तस्मिन् सह अन्वयः आदौ शृणोतु। सह अन्वयः तदन्वयः विशेषण पूर्वपद कर्मधारय समासः। सह अन्वयः तस्मिन् तदन्वये। अस्तु महोदय। तदन्वये शुद्धिमत् शब्दस्य तकारान्तः शुद्धिमत् शब्दस्य
सप्तमी विभक्ति पुल्लिंगम सप्तमी विभक्ति एकवचनम विग्रहवाक्यं किम्? शुद्धिमति शुद्धिमत् अस्य गुणवान् अस्ति इति गुणवान् गुणवत् अस्य विग्रहवाक्यं किम्? गुणः अस्ति इति शुद्धिमत् अस्ति शुद्धमतिः तस्य सः अस्ति इति शुद्धिः अस्य अस्ति शुद्धिमान् शुद्धिः अस्य अस्ति इति शुद्धिमत् मतु प्रत्यय मतु प्रत्यय and प्रसूतः प्रथमा अकारान्तः पुल्लिङ्गः प्रथमा विभक्ति एकवचनम् and शुद्धिमत्तरः that's also अकारान्तः पुल्लिङ्गः शुद्धिमत् शब्दस्य प्रथमा विभक्ति एकवचनं शुद्धिमत्तर इति एक तरः प्रत्ययान्तरूपं प्रत्यय सो प्रसूतः इति कृदन्त नास्ति प्रसूतः कृदन्तः अस्ति प्र उपसर्गेण शु धातु कृत प्रत्ययः एक प्रत्यय परन्तु कृत प्रत्यय पण शब्द इदानीं सः एकं शब्दस्य निर्माणं करोति खलु सः अकारान्त शब्दः इदानीं तस्य निर्माणं कथम् अभवत् इति वक्तव्यम् यथा वयं वदामः खलु शुद्धिमती इति तद्धितान्तशब्दः यथा प्रसूत इति कृदन्तशब्दः कृतप्रत्ययान्तशब्दः दिलीपः अकारान्तः पुल्लिङ्गः प्रथमा विभक्ति एकवचनम् and इति इव अव्ययम् राजेन्दुः उकारान्तः पुल्लिङ्गः प्रथमा विभक्ति एकवचनम् का सः समासः समासः मया उक्तम् राजेन्दुः राजा इन्दुः इव उपमान उत्तरपद पूर्व कर्मधारी पूर्व कर्मधारय समासः उपमान उत्तरपद कर्मधारय समासः and इंदुः also उकारान्तः पुल्लिङ्गः प्रथमा विभक्ति एकवचनम् and क्षीरनिधौ क्षीरनिधि शब्दस्य इकारान्तः पुल्लिङ्गः क्षीरनिधि शब्दस्य सप्तमी विभक्ति एकवचनम् उत्तमम् उत्तमम् पठतु कोऽपि साहाय्यं करोतु इदानीं पठतु अन्य कोऽपि वदतु पठतु त्रयः जनाः एव पठन्ति न अन्य कोऽपि पठन्तु सर्वे वीडियो उद्घाटयन्तु मम प्रार्थना अस्ति सर्वे वीडियो उद्घाट्य अत्र कक्षायां भवन्तु व्याकरणांशः समासस्य तदन्वये सः अन्वयः तदन्वयः तस्मिन् विशेषण पूर्वपद कर्मधारयः अकारान्तः पुल्लिंग सप्तमी एकवचनम् शुद्धिमति शुद्धिः अस्य अन्वयस्य अस्ति इति शुद्धिमान् तस्मिन् मतु प्रत्ययः तकारान्तः पुल्लिंग सप्तमी एकवचनं शुद्धिमत् शुद्धिमत्तरः द्वयो अतिशयेन शुद्धिमान् अतिशयेन शुद्धिमान् द्वयोः अतिशयेन शुद्धिमान् इति तरप् प्रत्ययः अकारान्तः पुल्लिंग प्रथमा एकवचनं राजेन्दुः राजा इंदुः इव उपमानोत्तर पद कर्मधारय उकारान्तः पुल्लिंग प्रथमा एकवचनं क्षीरनिधौ क्षीरस्य निधिः क्षीरनिधिः तस्मिन् का समासः युगल महोदय समासः जानाति खलु हाँ षष्ठी तत्पुरुष महोदय हाँ उत्तमम् क्षीरनिधि तस्मिन्
षष्ठी तत्पुरुषः इकारान्तः पुल्लिङ्गः सप्तमी एकवचनं प्रसूतः प्रयोगं सु शुम् इति सम् मूल धातु अस्ति शुम् तस्य सु सुन् इति रूपं भवति सुन् मूल धातु अस्ति तत्परं सु अभवत् पप्र उपसर्ग अस्ति प्राणी गर्भ विमोचने आत्मनेपदी आत्मनेपदी हम्म। कत् कतः प्रत्यान्तः प्रत्यन्तः प्रत्यान्त अकारान्तः पुल्लिङ्गः प्रथमा एकवचनं दिलीपः अकारान्तः पुल्लिङ्ग प्रथमा एकवचनम् इन्दुः उकारान्तः पुल्लिङ्ग प्रथमा एकवचनम् उत्तमम् युगल महोदय भवान् एतस्य श्लोकस्य वर्णनं कर्तुं शक्नोति वा एकवारं हिंदी भाषायां वदतु चिन्ता मास्तु अहं ज्ञातुम् इच्छामि यत् सर्वे अवगन्तुं शक्नुवन्ति न वा उसी वंश में शुद्धिमती प्रसूत शुद्धिमत दिलीप आपको यही शब्द यूज करना ऐसा जरूरी नहीं है आप क्या समझे हैं वो आप समझाइए हम लोग को दिलीप नामक राजा जो कि शुद्धिमती शुद्धिमती शुद्धिमतर रघुवंश में हुए थे वो वे चंद्रमा की तरह चमकने वाले और मतलब जो कि विभूति थी उनकी यानी उसकी आभा जो थी उनकी बहुत मतलब प्रतिभा थी और जैसे कि क्षीर सागर में वो देखकर सूर्य चंद्रमा चमकता है उसी तरह की उनकी आभा थी बहुत अच्छा बहुत अच्छा हिमी महोदय भवान् वक्तुं शक्नोति वा सरल संस्कृतेन वदतु हिमी महोदय अस्ति वा अस्तु अन्य कोऽपि वक्तुम् इच्छति वा हीना मेहता महोदय आं भवान् किं पृष्टवान् अहं न श्रुतवती अहं पाकशालायाम् अस्मि अस्तु तर्हि अस्य श्लोकस्य अर्थः अस्मान् बोधयितुं शक्नोति वा भवान् उक्तवान् अहं तु उक्तवान् आसम् परन्तु भवती अवगच्छति न वा इति मया ज्ञातव्यम् आम् अहं पुनः एकदा अपि पठामि कारण पाकशालायाम् अस्मि तेन कारणे किञ्चित् ध्यानं नास्ति परन्तु अहं प्रयत्नं करिष्यामि दिलीपः बहु किं यदा क्लिष्टः अस्ति चेत् त्यजतु आवश्यकता नास्ति यदा जयलक्ष्मी भगिनी जयलक्ष्मी BS महोदय सम्यक् नास्ति महोदय किं सम्यक् नास्ति अर्थं स्वास्थ्यं सम्यक् नास्ति वा महोदय अस्तु अस्तु शीघ्रं स्वास्थ्यं पुनः लाभं कुर्वन्तु सत्यनारायण महोदय I want participation of everyone. It is not like I am a teacher and I am going on teaching. I want your active participation also. I can try in English, Mahoday. हाँ English में हाँ try करो
करोतु। A king called Dilipa, who was born in the family who belonged to the Surya Vansha family, was born, and he was just like the aura of the moon in that ocean of milk. उत्तमम्। भवती अवगन्तुं शक्नुवन्ति, एतदेव मम अभिप्रायः। So far as you understand the श्लोक, संस्कृतेन वाक्यं बहु क्लिष्टः भवति। केन कारणेन क्लिष्टः भवति? सरलसंस्कृतेन वदतु। अस्तु, चिन्ता मास्तु। अनन्तरं पश्यामः। महोदय, एकः सन्देहः अस्ति। वदतु। शुद्धवत्तरः इति तरप् प्रत्ययं प्रयोगम् अस्ति खलु द्वयोर्मध्ये। Like here, what are the comparing entities here? Like Dilipaha and Chandra or someone else? No. Dilipa and Raghuvansha. Raghuvansha is a Shuddhiman Vansha, and Dilipa was above Raghuvansha. In comparison to the Raghuvansha itself, he was more pious, or he was more Shuddhimattaraha than the Raghuvansha. And hence the question. Shuddhimattaraha, tara pratyayasa prayoga. Okay. So he is compared to his ancestors of that Vansha. Exactly. Okay. Astu. इमे महोदय स्वागतम्। भवान् वक्तुं शक्नोति वा संस्कृतेन? न महोदय, अग्रे कक्षायाम् अहं वदामि। अस्तु तर्हि 12 श्लोकानाम् अध्ययनं, श्लोकस्य अध्ययनम् अस्माभिः समाप्तम्। इदानीं दिलीपस्य वर्णनं क्रियमाणमस्ति, कथं दिलीपः आसीत् इति। व्यूढो रस्को वृषस्कन्दः शालप्रांशुर्महाभुजः आत्मकर्मक्षमं देहं क्षात्रो धर्म इवाश्रितः। व्यूढो रस्को वृषस्कन्दः शालप्रांशुर्महाभुजः आत्मकर्मक्षमं देहं क्षात्रो धर्म इवाश्रितः। सः कीदृशः आसीत्? व्यूढो रस्कः। व्यूढो इत्युक्ते व्यूढं महान्तम् उरः यस्य सः। व्यूढं महान् उरः वक्षस्थलं तस्य विशालम् आसीत्। विशाल वक्षस्थलं बलवतां चिह्नं, प्रतीक चिह्नम् अस्ति। बलवता प्रयतन्ते तां प्राप्तुम्। Big chested, as we say, wide chested, broad chested. Vyudho raskah. So vyudho raskah vrushaskandah. आदौ व्यूढो रस्क विशाल, वयं जानीमः विशाल वक्षस्थल प्राप्तिः पुरुषस्य अतीव बलवत्वम् उपदिशति। Okay? So all the young males are going into the gym to have broad shoulders and broad chest. Because it shows you have the more bal inside you. So it is one of the qualities of being a balwan. Vrushaskandha. Uraskartham chesta. Uraha ityukte chesta. Vakshasthala. Chest. Vrushaskandha. Vrushasya skandha iva skandha yasya saha. Vrushaskandha. Vrushasya skandha इव स्कंदः यस्य सः वृषस्कंदः। सः महान् बलशाली आसीत्, अपि च कमपि भारम् उत्तोलयितुं सः शक्तः आसीत्। यदा वयं वृषभं पश्यामः तदं कीदृशी आकृति अस्माकं समक्षम् आगच्छति? उन्नतकायः, बलवान् इति कश्चित् प्राणिः।
तादृशमेव दिलीपस्य अत्र वर्णनं क्रियमाणमस्ति। द्विविधोरस्कः वृषस्कन्धः तादृशमेव शालप्रांशुः, शाल इति कश्चित् वृक्षः, सृजवृक्षः इति वयं वक्तुं शक्नुमः। उन्नतः कश्चित् वृक्षः, तस्य वक्षस्तेन सदृशी सः उन्नतः आसीत्। शालवृक्षः इव प्रांशुः इत्युक्ते उन्नतः, शालवृक्षस्य इव उन्नतः सः आसीत्। शालप्रांशुः महाभुजः, तस्य भुजः जानुपर्यन्तम् आसीत्। यथा वयं रामस्य वर्णनं कुत्रापि श्रूयते, तत्र आजानुभुजशरचापधर सङ्ग्रामजितशरदूषणम्, आजानुभुज, तर्हि जानुपर्यन्तं तस्य भुजौ आस्ताम्। अतः आजानुपर्यन्तं भुजा किञ्चित् सौन्दर्यम् आख्याति। सो व्यूढोरस्को वृषस्कन्धः शालप्रांशुः महाभुजः. Just imagine this sort of a person in front of you. If the person, you must have learnt about Khali of our English, we are wrestling, who are interested in wrestling. Khali is like 7.5 feet tall, huge chest and a huge mallaha asi. Idanimapi asti, parantu sah nivruttah. Parantu यथा वयं तं पश्यामः तर्हि अस्माकं मनसि एकः प्रश्नः जातः, वयं स्वकीयं कार्याणि कर्तुं सक्षमः वा? सः सम्यक् उपवेष्टुं शक्नोति वा? धावितुं शक्नोति वा? स्वकीयानि कार्याणि कर्तुं शक्नोति वा? कालिदासः वदति दिलीपः शक्नोति, तस्य समीपम् आत्मकर्मक्षमं देहम् आसीत्। सः स्वयं कार्याणि कर्तुं सक्षमः आसीत्। पुनः एतदपि पश्यतु, सः राजा आसीत् खलु, तस्य एतादृशम् आकारः आवश्यकम्। यतः राज्यभारं ते राज्यं कुर्वन्ति। अन्य राजानः यदा यदा तस्य आकारः लघु अस्ति चेत् सर्वे राजानः तस्य उपरि आक्रमणं कुर्वन्ति खलु। परन्तु यदा एतावत् आकारः बलवत्तरः यत् दिलीपः अस्ति, तस्य राज्यम् उपरि न कोऽपि आक्रमणं करोति, बलमपि न भवति। अस्तु, अत्र आत्मकर्मक्षमं देहं, यदा वयं कोऽपि मिलिटरी मैन पश्यामः, if is very thin and tall and everything, so we don't think that he belongs to this place. It doesn't belong to military, or it doesn't belong to police or like that. For being in that condition, in that place, you have to be strong enough. You have to be you have to have a lot of bal inside you. Accordingly, Dilipah was Vyudhorasko Vrishaskandaha Shalapranshuhu Mahabhujaha Tadashameva Tasya Varadanam Atma Karma Kshamam Deham Tasya Deha Atma Karma Kartum Shaknoti Tasya Akarha Kidrishaha Asit. Punha ekvaram savadati Kshatro Dharma iva Ashritaha. Idanim Kavi Kalidasa vadati Tasya Deham Drishtva Sakshat iti bhasati yat Kshatriya Dharma eva Deham Sikrutya Janma Labhatva iti Tasya Manasi Agachati. Sakshat Kshatriya Dharma eva Dilipasya Deham Sikrutya भूमौ आगच्छति इति तस्य मनसि विचारः आगच्छति। साक्षात् क्षत्रियस्य उपमा, यथा वयं रामस्य वर्णनं कुर्मः, रामो विग्रहवान् धर्मः,
धर्मस्य विग्रहवान् एव रामः तादृशमेव क्षत्रियस्य विग्रह एव मूर्तिमन्तस्वरूपम् एव दिलीपः आसीत् इति कालिदास वक्तुमिच्छति। अत्र साक्षात् क्षत्रियत्वम् एव मूर्तिमन्तस्वरूपम् इति दिलीपमध्ये अस्ति। अतः व्यूढोरस्को वृषस्कन्दः शालप्रांशुर्महाभुजः आत्मकर्मक्षमं देहं क्षात्रो धर्म इवाश्रितः इति अर्थः। श्लोकस्य अर्थः अवगन्तुं शक्नोति खलु? इदानीं पदच्छेदं वयं कुर्मः। का करोति इदानीं? करोतु इदानीं। व्यूढो इस् महान्। व्यूढो रसकः वृषस्कन्दः शालप्रांशुः महाभुजः आत्मकर्मक्षमं देहं क्षात्रः धर्मः इव आश्रितः। उत्तमम्। पुनः एकवारं वदतु। व्यूढो रसकः। व्यूढो रसकः। उत्तमम्। वृषस्कन्दः। वृषस्कन्दः। शालप्रांशुः। शालप्रांशुः। महाभुजः। महाभुजः। उत्तमम्। आत्मकर्मक्षमं। आत्मकर्मक्षमम्। उत्तमम्। देहं। देहं। क्षात्रः। क्षात्रः। धर्मः। धर्मः। इव आश्रितः। आश्रितः। उत्तमम्। एकनिमिषं कमिंग जस्ट। समाप्तम्। इदानीं सन्धिः। दक्षा भगिनी सन्धिः वदतु कृपया। सन्धिः व्यूढ उरस्कः व्यूढः उरस्कः गुणसन्धि। गुणसन्धि। हाँ તમે બે જણા ડિસાઈડ કરી લો કઈ સંધિ છે પછી વાત કરો। व्यूढो रस्कः अस्मिन् का संधि अस्ति? Is it विसर्गस्य ऊत्वम् and then गुण? उत्तमम्। विसर्गस्य उत्वम् तथा गुणसन्धिः गुणादेशः। व्यूढः पुरः। इदानीं व्यूढो रस्को वृषस्कन्दः अनयोः मध्ये का सन्धिः? उषा भगिनी वदति वा? प्रयत्नं करोमि। हाँ, व्यूढो रस्को वृषस्कन्दः अनयोः मध्ये। व्यूढः उरस्कः वृषस्कन्दः again विसर्गस्य उत्वम् and गुणसन्धि। उत्तमम्। व्यूढो रस्को रस्कः तथा वृषभ वकार अस्ति। केन कारणेन विसर्गस्य उत्वम् अभूत् वक्तुं शक्नोति वा? अहं विस्मृतवती, रूल्स् विस्मृतवती। अस्तु। मृदुव्यञ्जनमस्ति चेत् विसर्गस्य उत्वं भवति अनन्तरं गुणादेशः भवति। पूर्वम् आवश्यकं न रस्वकार आवश्यकम्। व्यूढो रस्कः वृषस्कन्दः। रस्कः वृषस्कन्दः। अकार विसर्गस्य पूर्वं ह्रस्व अकार अस्ति अनन्तरं मृदुव्यञ्जनम् अस्ति चेत् विसर्गस्य उत्वं भूत्वा गुणादेशः भवति। व्यूढो रस्को वृषस्कन्दः। इदानीं वृषस्कन्दः शालप्रांशुः इति अस्ति। सत्या भगिनी वदति। विसर्गस्य सकारादेशः अनन्तरं श्रुत्वसन्धि। उत्तमम्। वृषस्कन्दः शालप्रांशुः। शालप्रांशुः महाभुजः। विसर्गस्य रेफसन्धि। विसर्गस्य रेफादेशः।
रेपादेशः नेक्स्ट आत्मा कर्मक्षमम् अनुस्वार संधि अनुस्वार संधि and शास्त्रो विसर्गस्य उत्वम क्षात्रो विसर्गस्य उत्वम and इवाश्रितः सवर्ण दीर्घ just don't say visargasya utvam, also say and gunadesha. Okay, visargasya because without the gunadesha we will not get okara, right? Okay, visargasya utvam adhikam gunadesha kshatro. Now dharma इवाश्रितः सवर्ण दीर्घ संधि dharma adhikam iva धर्मः इव विसर्गस्य लोपः विसर्गस्य लोपः केन कारणेन लोपः विसर्गस्य परे स्वर अक्षरम् अस्ति चेत् विसर्गस्य अकार विहाय अन्य कोऽपि स्वरः अस्ति चेत् तस्य विसर्गस्य लोपः भवति उत्तमम् इवाश्रितः सवर्ण दीर्घ संधि उत्तमम् इव आश्रितः उत्तमम् सर्वे अवगन्तुं शक्नुवन्ति इति मन्ये आं महोदय दक्षाबेन समझाया છે ને પછી એમ નહીં કહેતા ભૂલી ગયા समझाइए व्यूढ़ उरस्कः गुणसन्धि व्यूढ़ो रस्कः वृरो रस्कः वृषस्कन्धः विसर्गस्य उत्वम् अधिकं गुणादेशः शालप्रांशुः महाभुजः विसर्गस्य रेफादेशः क्षात्रः अधिकं धर्मः विसर्गस्य उत्वम् अधिकं गुणादेशः धर्मः अधिकम् इव विसर्गस्य लोपः भावार्थः रीटा भगिनी पठतु दिलीपः क्षात्रबलयुतः क्षात्रगुणोपेतः च आसीत् तस्य वक्षस्थलं विशालम् आसीत् तस्य स्कन्धः वृषभस्य स्कन्धः इव शक्त्युपेतः आसीत् उन्नतकायस्य तस्य बाहु दीर्घौ आस्ताम् उत्तमम् अवगच्छन्ति वा सर्वे उषा भगिनी सामान्यार्थ अपि पठतु शक्त्युपेतः हैविंग द स्ट्रेंथ सामान्य अर्थः मूर्तिमान क्षत्रिय धर्मः इव विशाल वक्षाः बली दीर्घ बाहुः उन्नतः दिलीपः एवं भूतः स्थितः इंग्लिश meaning King Dilipa had a perfect body suitable for a warrior. He was sturdy and tall with broad chest, long arms and strong shoulders. इसका हिंदी अनुवाद हिंदी आप बता दीजिए थोड़ा सा प्रयत्न करते हैं हम वो चौड़ी छाती वाला बहुत ऊंचा और बहुत भारी क्या बोलते हैं कंधों वाला और बहुत बड़े टॉल शरीर बहुत बड़ा विशाल उसका विशालकाय शरीर वाला भुजा उसकी बहुत लंबी और दीर्घ मतलब और अपने काम में उसका शरीर जो है बिल्कुल जैसा उसका शरीर काम है वैसा ही उसका शरीर है सक्षम स्टर्डी किम अस्ति क्षत्रियों का रूप धर्म हो जैसे महोदय एकः संशयः क्षात्रम् इत्युक्ते तद्धित प्रत्यय क्षत्रस्य अयं क्षात्रः क्षत्रियस्य अयं क्षात्रम् धन्यवादः वयम् आगच्छामः चिन्ता मास्तु स्टडी किम् अर्थम् See, this is an overall
description of Dilipa, not word to word translation. अस्तु अस्तु अस्तु. इदानीं व्याख्या विश्लेषणं तथा विभक्तिः. वदतु. का वदति? उषा भगिनी वदति वा? अहं प्रयत्नं करिष्यामि. हीना अस्तु. करोतु. व्यूढ उरस्कः प्रथमा विभक्ति एकवचन. आदौ क्रियापदं किम्? अच्छा. अस्माभिः अत्र अध्याहर्तव्यं भवति. आम् आम् अस्ति. आसीत् अथवा आसीत्. सम्यक्. स्थितः. सो प्रथमा विभक्ति मध्ये व्यूढ उरस्कः वृक्षस्कन्धः. वृक्ष नास्ति, वृष. सॉरी ऋषभस्य वृषस्कन्धः. वृषभस्य स्कन्ध समान. शालप्रांशुर्महाभुजः समस्तपदमस्ति. अस्तु. आत्मक द्वितीया विभक्ति मध्ये एंड इवाश्रितः प्रथमा विभक्ति मध्ये. द्वितीया धर्मः अपि प्रथमा विभक्ति. छात्रः अपि प्रथमा विभक्ति. एंड द्वितीया विभक्ति मध्ये देहम् आत्मकर्मक्षमम्. उत्तमम्. अस्तु. इदानीम् अन्वयः कर्तुं शक्नोति वा? आम्, प्रयत्नं करिष्यामि. अन्वय की वाक्य अन्वय रचना अपेक्षा आकांक्षा क्रमेण अन्वयः करणीयः. प्रश्नान् माध्यमेन. अस्तु अस्तु. कः आश्रितः? कः आसीत् अथवा स्थितः? कः आसीत्? कः आसीत्? छात्रः आसीत्. छात्रः आसीत् वा? अत्र पश्यतु. एतानि सर्वाणि विशेषणानि दिलीपस्य एव अस्ति खलु? दिलीपः अध्याहर्तव्यम्. कीदृशं दिलीपः? कीदृशः दिलीपः? व्यूढ उरस्कः, वृषस्कन्धः, शालप्रांशुः, महाभुजः, आश्रितः. इदानीं पुनः किम् इव? छात्रः इव. पुनः कीदृशः? धर्मः इव. छात्र धर्मः इव. किम् आश्रितं? किम् आश्रितः? देहम् आश्रितः. कम् आश्रितं? कम् आश्रितः? देहम् आश्रितः. पुनः कीदृशः? कीदृशम् आश्रितः? आत्मकर्मक्षमम् आश्रितं. पुनः कीदृशं? देहम् आश्रितः. आत्मकर्मक्षमं देहम् आश्रितः. अस्तु. महोदय, आश्रितः क्रियापदं नास्ति किम्? न, आश्रितः क्त प्रत्ययान्त शब्द. Generally we take only tiganta as a kriyapadam. These are all krudanta, so we are not taking krudanta as a kriyapadam. Even if there is no krudanta, we take asti, bhavati likewise as a kriyapadam, and accordingly we base our akanksha on that. Asti, bhavati, पठितवान् अत्र मत पठितवान् की क्रियापदं नास्ति. क्रिया दर्शयति. ध्यानेन शृण्वन्तु. अयं पदमिदं क्रियां दर्शयति, परन्तु क्रियापदं नास्ति. क्रियां दर्शयति, परन्तु क्रियापदं नास्ति. अहं गतवान्, एका क्रिया मया कृता, परन्तु अहं गतवान् आसम्. संपूर्ण वाक्यं भवति. तिङन्तम्, अहं गतवान् आसम्. So there has to be one tigantam in the sentence. Gradually, as we progress,
we have to use lesser and lesser Kurdanta and use more and more Tinganda Padam. पूर्ण अन्वय वदामि वा? वदतु वदतु. दिलीपः सारी न दिलीपः व्यूढ उरस्कः वृषस्कन्दः शालप्रांशुः महाभुजः दिलीपः आत्मकर्मक्षमं देहम् आश्रितः क्षात्रः धर्म इव स्थितः. अस्तु, सर्वे विशेषण अनन्तरं दिलीपः आसीत्. Now, what I have taken is sthitaha as a kriya padam or sthitaha asit. Astu. Kaha sthitaha asit? Dilipaha adhyahratam. Dilipaha sthitaha asit. कीदृशः दिलीपः स्थितः आसीत्? व्यूढो रस्को वृषस्कन्दः शालप्रांशुः महाभुजः. दिलीपः स्थितः आसीत्. पुनः कीदृशः आश्रितः स्थितः आसीत्? किम् आश्रितः अथवा कम् आश्रितः आसीत्? देहम् आश्रितः आसीत्. कीदृशं देहम् आश्रितः? आत्मकर्मक्षमं देहम् आश्रितः आसीत्. पुनः कीदृशः? क्षात्र इव धर्मः इव आश्रितः आसीत्. So these are all upaman dadati. Yatha Dilipah आत्मकर्मक्षमं देह आश्रितः स्थितः तादृशम् एव धर्म एव क्षात्र एव धर्मः देह आश्रिता स्थिता इति भासते. Like the Kshatriya dharma itself has taken a birth, it is the Dilipasya Vardhanam or Akara Tadrasham eva Asi Yatra Yat Sakshat Kshatra Dharma eva Deham Ashritya Sthitaha iti. Ashritaha is obtained? To take shelter or anything. Obtain, okay. To take shelter. Astu. Vyudho raskaha vrushaskandaha shalapramshuhu mahabhujaha atmakarmakshamam deham kshatraha dharma iva ashritaha sthitaha. This is the anvaya. We already did. Now vyakranamshaha samasascha. Vyudho raskaha. Vyudham uraha yasya saha. Bahuvrihi samasa. Vyudham mahan. Vyudham ityukte mahan. Uraha vakshasthalam yasya saha bahuvrihi samasa. Atra kap pratyaya bhavati. Atra ka iti ante shruyate. Vyudho raskaha. Akaranta pullinga prathama vibhakti ekvachanam. Vrushaskandha. Vrushasya skandha iva skandha yasya saha. उपमान पूर्व पद बहुव्रीहि समास. एतत् अस्माभिः न पठितं परन्तु वै अस्माभिः पठितव्यं. यथा गजाननः गजस्य आननः इव आननः यस्य सः गजाननः तादृशमेव वृषस्य स्कन्दः इव स्कन्दः यस्य सः बहुव्रीहिः समासः. अकारान्त पुल्लिंग प्रथमा विभक्ति एकवचनम्. एतानि सर्वाणि दिलीपस्य विशेषणानि सन्ति. अतः सर्वाणि पदानि प्रथमा विभक्तौ एव सन्ति. इदानीं शालप्रांशुः. शालः इव प्रांशुः. उपमा पूर्वपद कर्मधारयः. कारान्त पुल्लिंग प्रथमा विभक्ति एकवचनम्. महाभुजः. महान्तौ भुजौ यस्य सः बहुव्रीहि समासः. महान्तौ भुजौ यस्य सः बहुव्रीहि समासः. अकारान्त पुल्लिंग प्रथमा विभक्ति एकवचनम्.
Atmakarmaksham. Atmakarma. No, so these are Atmakarmaksham. There are 3 words. So we will split 2 and then add one another. Atmakarma. Atmanah karma. Shashti Tatpurush. Atmanah karma. Atmakarma. Atmakarma. Katmakarma kshamaha. Atmakarmani kshamaha. Saptami Tatpurushamasa. Atmakarmani kshamaha tam. Atmani Atmakarmani kshamaha tam. Atmakarma kshamam deham. Deham ityukte karanta पुल्लिंगे अपि भवति नपुंसकलिंगे अपि भवति देह शब्द द्वितीया विभक्ति एकवचन क्षात्रः महोदय देहं पुल्लिंगे कथम् अभवत् देहम् अस्ति प्रातिपदिकम् देहः शब्द पुल्लिंगे अपि अस्ति नपुंसकलिंगे अपि अस्ति अस्तु क्षात्रः क्षत्रस्य अयं तद्धितान्त शब्द यस्मिन् क्षत्रवृत्तिः अस्ति क्षत्रस्य वृत्तिः यस्मिन् अस्ति अथवा यस्य अस्ति सः क्षात्रः अकारान्त पुल्लिंग प्रथमा विभक्ति एकवचनं धर्मः अकारान्त आकारान्त नास्ति अकारान्त अकारान्तः पुल्लिंग प्रथमा विभक्ति एकवचनम् आश्रितः अकारान्त पुल्लिंग प्रथमा विभक्ति एकवचनम् आंग उपसर्गेण च श्रीय इति धातु कृत प्रत्ययः इव अव्ययपदम् उपमान् द्योतयति अयं पदम् अस्तु महोदय अन्वय एक बार पुनः हाँ आप पूरा अन्वय करना चाहेंगे या व्याकरण जानना चाहेंगे नहीं हम करोमि हाँ करो शुद्धम् अस्ति प्रयत्नं करोमि करोतु दिलीप अधिदेश अस्ति आसीत् अपि मत जो कि अधिदेश अस्ति तो दिलीप उसका आदौ किं करणीयम् आदौ आसीत् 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 आश्रितः आश्रितः स्थितः अत्र स्थितः इति अध्याहृतं स्थितः अथवा आसीत् whatever you want to take आसीत् कः आसीत् दिलीपः आसीत् कः आसीत् दिलीप आसीत् कीदृश दिलीप आसीत् विसर्ग वदतु दिलीपः कीदृशः आसीत् कीदृशः दिलीपः आसीत् दिलीपः ब्यूड् उरस्कः आसीत् पुनः कीदृशः दिलीपः आसीत् दिलीपः दिलीपः वृषस्कन्धः ब्यूड् उरस्कः आसीत् पुनः दिलीपः कीदृशः आसीत् दिलीपः ब्यूड उरस्कः वृषस्कन्धः साल प्रांशु आसीत् दिलीपः पुनः कीदृशः आसीत् दिलीपः ब्यूड उरस्कः वृषस्कन्धः साल प्रांशुः महाभुजः आसीत् दिलीपः कम आसीत् दिलीपः ब्यूड उरस्कः वृषस्कन्धः सालु प्रासु महाभुजः देयम् आश्रितः स्थितः आसीत् दिलीपः कीदृशं देहम् आश्रितः आसीत्
दिलीप व्यूडुरुष्क वृस्कंद सालुप्रांशुः महाभुज दे आत्मकर्म क्षमं देहम आश्रित आसीत्। दिलीप किमिव आश्रितः आसीत्। किमिव आश्रित आसीत्। दिलीप व्यूढुरुष्कः विस्कन्दः सालुप्रांशुः महाभुजः आत्मकर्मक्षमं देहं आश्रितः छात्रधर्म इव आसीत्। स्थितः आसीत्। उत्तमम्। धन्यवादः। सर्वे अवगन्तुं शक्नुवन्ति खलु? आं महोदय। सन्देहः नास्ति? न महोदय। महोदय क्षमम् इत्युक्ते कः अर्थः? किं? क्षमम्। क्षमः able body. You are capable of doing something, so accordingly क्षमः, I am able to do this thing, so I am capable of doing this thing, so I am sakshamah. धन्यवाद। भवान् कप प्रत्यय कोविदा मध्ये